पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ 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 पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्।
ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो। ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्। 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 ॐ पत्नीमनोरमां देहि
मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् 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 ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं
तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं
तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम्